श्रीशनैश्चरस्तवराजः। श्रीगणेशाय नमः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशो पातु शिखी कण्ठनिभः घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। गृहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पातु अखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नाम बलर्युतां। सुखी पुत्री चिरायुष्य स भवेन नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखी कण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घशंश्रुजटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा। शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः कामेश्वरः। कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्मविधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयिता त्रियोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहुरात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरं शतं नाम्नां शौर्यच्छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। कृत्वा पूजां पठेन मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे। दशासु च गते सौरे तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः। विधाय लोहप्रीतात्मा नरो दुःखद्विमुच्यते। बाधाय अन्यग्रहाणां च यः पठे तस्य नश्यति। भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात्। रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान्
जायते नात्र संशयः। नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः। दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। गृहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पातु अखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतां। सुखी पुत्री चिरायुष्य स भवेन नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखी कण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घशंश्रुजटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा। शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः कामेश्वरः। कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो गृहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयिता त्रियोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहुरात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरं शतं नाम्नां शौरैश्छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। कृत्वा पूजां पठेन मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे। दशासु च गते सौरे तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः। विधाय लोहप्रीतात्मा नरो दुःखद्विमुच्यते। बाधाय अन्यग्रहाणां च यः पठेतस्य नश्यति। भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात्।
रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः। दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। गृहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पातु अखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतां। सुखी पुत्री चिरायुष्य स भवेन् नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखी कण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घशंश्रुजटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा। शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः कामेश्वरः। कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो गृहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयिता त्रियोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहुरात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयस्तवेः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरं शतं नाम्नां शौरैश्छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। कृत्वा पूजां पठेन मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे। दशासु च गते सौरे तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः। विधाय लोहप्रीतात्मा नरो दुःखद्विमुच्यते। बाधाय अन्नग्रहाणां च
यः पठेतस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। गृहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पातु अखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतां। सुखी पुत्री चिरायुष्य स भवेन् नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखी कण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घशंश्रुजटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा। शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः कामेश्वरः। कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। दुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयिता त्रियोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहुरात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरं शतं नाम्नां शौरैश्छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। कृत्वा पूजां पठेन मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे। दशासु च गते सौरे तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः।
विधाय लोह प्रीतात्मा नरो दुःखद विमुच्यते। बाधाय अन्नग्रहाणां च यः पठे तस्य नश्यति। भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात्। रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः। दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखी कण्ठनिभश्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। गृहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पातु अखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतां। सुखी पुत्री चिरायुष्य स भवेन् नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभशनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखी कण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घशंश्रुजटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा। शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः कामेश्वरः। कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्मविधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहुरात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरं शतं नाम्नां शौरेशछायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। कृत्वा पूजां पठेन मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे। दशासु च गते सौरे
तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः। विधाय लोहप्रीतात्मा नरो दुःखद्विमुच्यते। बाधाय अन्नग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात्। रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः। दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। गृहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पातु अखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतां। सुखी पुत्री चिरायुष्य स भवेन् नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखी कण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घशंश्रुजटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशि। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा। शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः कामेश्वरः। कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्मविधाता च सर्वकर्मावरोधकः। दुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयिता त्रियोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहुरात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरं शतं नाम्नां शौरैश्छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। कृत्वा पूजां पठेन मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति।
जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लोहप्रीतात्मा नरो दुःखद्विमुच्यते बाधाय अन्नग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम् शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पातु अखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुष्य स भवेन् नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभशनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखी कण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घशंश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभू विष्णुर्हरो गणपतिः कुमारः कामेश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रियोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहुरात्मा कर्ता दिनपतिः प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरं शतं नाम्नां सौरैश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन मर्त्यो
भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लोहप्रीतात्मा नरो दुःखद्विमुच्यते बाधाय अन्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत शनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम् शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पातु अखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुष्य स भवेन् नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखी कण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घशंश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभू विष्णुर्हरो गणपतिः कुमारः कामेश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः दुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रियोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहुरात्मा कर्ता दिनपतिः प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरं शतं नाम्नां शौरैश्छायासुतस्य यः
पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लोहप्रीतात्मा नरो दुःखद्विमुच्यते बाधाय अन्यग्रहाणां च यः पठे तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पातु अखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलर्युतां सुखी पुत्री चिरायुष्य स भवेन नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखी कण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घशंश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभू विष्णुर्हरो गणपतिः कुमारः कामेश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः दुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहुरात्मा कर्ता दिनपतिः प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः सर्वरोगहरो देवः
सिद्धो देवगणस्तुतः अष्टोत्तरं शतं नाम्नां सौरैश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लोहप्रीतात्मा नरो दुःखद्विमुच्यते बाधाय अन्यग्रहाणां च यः पठे तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पातु अखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलर्युतां सुखी पुत्री चिरायुष्य स भवेन् नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखी कण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घशंश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभू विष्णुर्हरो गणपतिः कुमारः कामेश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रियोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहुरात्मा कर्ता दिनपतिः प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः
नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छवेः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरं शतं नाम्नां सौरैश्छायासु तस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लोहप्रीतात्मा नरो दुःखद्विमुच्यते बाधाय अन्यग्रहाणां च यः पठे तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पातु अखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलर्युतां सुखी पुत्री चिरायुष्य स भवेन नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभशनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखी कण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घशंश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः कामेश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रियोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहुरात्मा
कर्ता दिनपतिः प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरं शतं नाम्नां शौर्यच्छायासु तस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लोहप्रीतात्मा नरो दुःखद्विमुच्यते बाधाय अन्यग्रहाणां च यः पठे तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा।